ीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप्छन्दः श्रीदत्तात्रेयो देवता द्रां बीजम् आं शक्तिः क्रों कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौं ॐ क्लां क्रूं क्लीं क्लों क्लां, श्री जपे विनियोगः अथ करन्यासः ॐ रां अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ दुं मध्यमाभ्यां नमः ॐ द्रीं अनामिकाभ्यां नमः ॐ द्रों कनिष्ठिकाभ्यां नमः ॐ द्राकर्तलकरपुष्ठाभ्यां नमः अथ हृदयादिन्यासः ॐ द्रां हृदयाय नमः स्वाहा ॐ द्रुं शिखाय वषट कवचाय हुं ॐ द्रौं नेत्रत्रयाय वषट द्रास्त्राय फट भुव स्वरोमिति दिग्बन्धः अथ ध्यानम् जगदं कोरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय चन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नापिशाचवत् दत्तात्रेयो हरिः साक्षाद् भक्तिमुक्तिप्रदायकाः वाराणसीपुरस्नायी कोल्हापूरजपादराः माहुरीपूरभिक्षासी शाही शाहीदिगम्बरा इन्द्रनीलसमाकारश्चन्द्रकान्तसमध्युतिः वैदूर्यसदृशस्फूर्तिश्चिञ्चिजटाधराः स्निग्धधाल्ययुक्ताक्षो अत्यन्तनीलकनीकाः ध्रुवक्षाश्मश्रुनीलाङ्कः शशाङ्कं सदृशाननः हासनिर्जितनिहारः कण्ठनिर्जितकम्बुकः मांसलांसो दीर्घबाहु पाणिनिर्जितपल्लवः विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः ृथूलशोणिललितो विशालजघनस्तः रम्भास्तम्भोपमानोरु रजानुपुर्वैकजङ्घकः गूढगुल्फा कुर्मपुष्ठो लसत्पादोपरि स्थलाः रक्तारविन्दसदृशाः रमणीयापदाधरा चर्माम्बरधरो योगी स्मर्तो गामी क्षणे क्षणे ज्ञानोपदेशं निरतो विपद्धर्णदीक्षिताः सिद्धासनसमासीन ऋजुकायोः सम्मुखाः वामहस्तेन वरदो दक्षिणैनाभयङ्करः बालोन्मतपिशाचिः वचीद्योक्ता परीक्षिता त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगा सर्वकामदा भस्मोद धूलि त सर्वांगो महापातक भुक्ति प्रदो मुक्तिदाता जीवन् मुक्तो न संशय एवम ध्यात्वा अनन्य मदवज्रं कवचं पठे मामेव पश्यन् सर्वत्र समया सह सञ्चरे दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशुरन्दमुरोगदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नामस्मरणेन नित्यम् अथ पञ्चोपचारैः सम्पूज्यं ॐ द्रामिति अष्टोत्तरशतजपेत् मूलदत्तात्रेयवज्रकवचम् ॐ दत्तात्रेया शिरा पातु सहस्राब्देषु संस्थिता भादं पातु अनुसूयेया चन्द्रमण्डलमाध्यगाः उर्चम मनो मया पातु हम छम दित्वल पद्मभू ज्योति रूपो अक्षणि पातु पातु शब्दास्मकः श्रुतिः नासिकां पातु गंधात्मा मुखं पातु रसात्मका जीवहा वेदआत्मकः पातु दंतोष्ठो पातु धर्मिकाः कपोलावतृभू पातु पातु, पातु, पातु पातु आशेषं ममात्वित स्वरात्मा षोडशाब्ज स्थिता स्वात्मा अवतादलं स्कन्धौ चन्द्रानुजा पातु भुजौ पातु कृताधिमू शत्रुजित पातु पातु वक्षास्थलं हरिः शात् पद्मगोमरुदात्मकः योगीश्वरेश्वरा पातु हृदयं हृदयास्थितः पाश्रवे भरी पार्श्ववर्ती पातु पार्श्वस्थिता स्मृतः हठयोगादियोगज्ञा कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारसरुषीरुहे नाभिस्तदेव वर्तमानो नाभिमहन्यात्मकोऽवतु वहिं तत्त्वमयो योगी रक्षतान्मणिपूरकं कटिं कटिस्थब्रह्माण्ड वासुदेवात्मको वतु बकारादिलकारान्त षट्पत्राम्बुजबोधका जल योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन गुरुसिद्धेश्वरोऽवतु वादिशान्त चतुष्पत्र सरोरुह निबोधकाः मूलाधारं महीरूपो रक्षतादवियनीग्रही पुष्टं च सर्वथा पातु ध्यानुन्यस्तकराम्बुजाः जङ्घे पातु अवधूतेन्द्रा पापघीतीर्थपावना सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतो केशवा चर्म चर्मा वर पा रक्ति प्रिय मासक पा मज्जा मज्जात्मकोव अस्ति स्थीरदीपाया मेधावेधापे शुक्र सुखकरा पात पाढ़ाकृति मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातुविषा धातु ज्ञानेन्द्रियाण्यजा बन्धून बन्धुत्तमापायां शत्रुव्या पातु शत्रुजित ग्रहारामधनक्षेत्रं पुत्रादिन भार्यां प्रकृतिवितपातु पाश्वादिन पातु साङ्ग्रभूत प्राणान् पातु प्रधानज्ञो भक्षादिन पातु भास्करः सुखं चन्दात्मका पातु दुःखात् पातु पुरान्तकः पशून् पशुपती पातु भूतिं भूतेश्वरो मम प्राच्यां शहरा पातु पातु अग्नेयां मखात्मकः याम्यां धर्मात्मकः पातु नैरुत्यां सर्ववैर्यत वराहा पातु वारुण्यां वायव्यां प्राणदोवतु कौवेर्यां धनदा पातु पातु वेषान्यां महागुरुः उद्ध्रवं पातु महासिद्धः पातु दस्तादजटाधरः रक्षाहीनं तुयत्स्तानं रक्षतु वादिनीश्वरा फलश्रुति एतन्मे वज्रकवचं या पटेच्छोणुयादपि वज्रकाया चिरञ्जीवी दत्तात्रेयोऽहं भुवं त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धिसङ्कल्पो जीवन्मुक्तोऽथ वर्तते इत्युक्तान्तरदधे योगी दत्तात्रेयो दिगम्बरा दलादनोऽपि तज पीवन्मुक्ता च वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवानिदं सकृच्छवणमात्रेण <Sakruchhaven> वज्राङ्गो भवदप्यसौ इत्येतद् वज्रकवचं दत्तात्रेयस्य योगिनः कृत्वा शेषं सम्भुमुखा पुनरप्याह पार्वती पार्वती उवाच एतत् कवचं माहात्म्यं वद विस्तरतो मम कृतकेन कदा जाप्यं किं कथं कथम् उवाच सम्मुष्टत्सर्वपार्वत्या विनयोदितं तृणु पार्वती वक्ष्यामि समाहितमनाविलम् शिव उवाच धर्मार्थकाममोक्षाणाम् इदमेव परायणम् हस्त्यक्ष्वरथ पादाति सर्वेश्वर्यप्रदायकं पुत्रमित्रकलत्रादि सर्वसन्तोषसाधनं वेदशास्त्रादिविद्यानां निधानं परमं हितं सङ्गीतशास्त्रसाहित्यसत्कवित्वविधायकं बुद्धिविद्या बुद्धिविद्यास्मृतिप्रज्ञां अति प्रौढीप्रदायकम् सर्वसन्तोषं करणम् सर्वदुःखं निवारणं शत्रुसंहारकं शीघ्रं यशा कीर्तिविवर्धनम् अष्टसङ्ख्या महारोगा सन्निपातात्रयो दशा विशन्तिर्मेहरोगकाः अष्टादश तु कुष्ठानि उल्मानि अष्टविधान्यपि अशीतिर्वातरोगाश्च चत्वारि स्तूपैत्तिकाः विंशतिश्लेमरोगाश्च चयचाथिकादयः मन्त्रयन्त्रकुयोगाध्याकल्पतन्त्रादिनिर्मिताः ब्रह्मराक्षसविताल कुष्माण्डादिग्रहोद्भवा नमगः समुद्भूता महापातकसम्भवाः सर्वे रोगाः प्रणश्यन्ति सहस्थावर्तना ध्रुवम् अयूतावृत्तिमात्रेण वन्ध्यापुत्रवती भवेत् भवेत् चैव पेचरत्वं प्रजायते सहस्रादयुतादर्वा सर्वकार्याणि साधये लक्षावृत्या कार्यसिद्धि भवत्येव न संशया मूलेषु तिष्ठन् वै कुरुते मासमात्रेण वैरीणं विकलेन्द्रियम् औदुम्बरतरोर्मूले बुद्धिकामेन दाप्यते श्रीरोक्षमूले स्वीकामि तिणी शान्तिकर्मणि ओजस्कामो श्रीकामे सकारके ज्ञानार्थी तुलसीमूले गर्भगेहे सुर्थिभिः धनार्थिभिस्तु सुक्षेत्रे पशुकामेस्तु गोष्टके देवालये सर्वकामेश तत्काले सर्वदर्शितम् नाभिमात्र जले स्थित्वा भानुमालोक्ययो जपेत् युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवे कण्ठमात्रे जले स्थित्वा यो रात्रोकवचं पठेत् ज्वरापस्मारकुष्ठादि तापज्वरनिवारणं यन्त्र यत्सास्थिरं यद्धत् प्रसन्नं तन्निवर्तते तेन तत्र हि दत्तव्यं तथा सिद्धिर्भवेध्रुवम् इत्युक्ता न च शिवो गौरी रहस्यं परमं शुभम् यः पठेत वज्रकवचम् दत्तात्रेयोऽसमो भवेत् एवं शिवेन कथितम् इमवत्सुताय प्रोक्तमन् दलादमुनै अत्रिसूतेन पूर्वं या कोऽपि वज्रकवचं पठतिह लोके दत्तोपमश्चरति योगीवरश्चिरायुः ओम सद्गुरु तत्स्री दत्त ब्रह्मार्पणमस्तु इति श्री रुद्रयमाले महेश्वर संवादे दत्तात्रेय वज्रकवच स्तोत्रम संपूर्णम आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद